ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम श्री भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् चतुर्थं दशकम् अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनम् च कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिभिर्यमैराप्लवादिनियमैश्च भाविताः कुर्महे दृढममी सुखासनम् पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततम् प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषया तथापहृत्य स्महे भवदुपासनोन्मुखाः अस्फुटेव कुशिते प्रयत्नतः धारये मदिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरम् त्वद्वपुः सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाशयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनाम् सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि देव भासते तत्समास्वदनरूपिणीं स्थितिम् त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम् इत्थमभ्यसन निर्भलोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदातिवत् त्वत्समाधिविजयेत् यः पुनर्मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यजशुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलरक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोत्थपहरालये यदा शेषवक्त्रदहनोष्मनाद्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदे तवा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु मथुरां विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षिति पयो महो निलद्यो महत्प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशी व्रजन् विच्युतिन्न भजते जगत्पते। सच्चिदात्मक भवद्गुणोदयान्
उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चमं दशकं विराट्पुरुषोत्पत्तिवर्णनम्। व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राकृतप्रक्षये मायायान् गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्युश्च तदामृतं च समभून्नान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यताः किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यविभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्थकालविगता वीक्षांसि सृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्यस्याः सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृज्योत माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोतिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमाणिनो कृतदिशा वातार्कपाश्यस्विनः वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहं कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवाश्रिजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्योमततः सज्जित विभो स्पर्शन् ततो मारुतम् तस्माद्रूपमतो महोत च रसम् तोयं च गन्धं महीन् एवं माधव पूर्वकलनादाद्याद्य धर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात्
एते भूतगणास्ततेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिन्नुतगुणस्त्वत्त्वान्य विशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैर्यन्यम् हैरण्यमण्डव्यतः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाह्वयम् साहस्रैः करपादमूर्ध्निवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमान् त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनम् पञ्चमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ षष्ठमं दशकम् विराट् देहस्य जगदात्मत्ववर्णनम्। एवं चतुर्दश जगन्मयतान् गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि देवरसातलन्ते पुल्पद्वयन् खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नदरोत्तरोष्ठौ तारागणाश्च दशनाश्यमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वा जलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयः स्वरगणा मुखरन्ध्रमग्निः देवा भुजास्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनस्सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये क्षेपः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहु चारुरुयुग्मचरणं करुणाबुधे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाट्यः सरित्समुदयस्तरवश्च रोमा जीयादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसान समये स्मरणीयमाहुः
तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मत्ववर्णनं नाम षष्ठमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च। एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योत्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकम् यो भूस्फीतरजो विकार विकसन्नानासिसृक्षारसः सोऽयौ विश्वविसर्गदत्त हृदयः सम्पश्यमाणः स्वयं बोधं खल्वनवाप्य विश्वविषयन् बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत् त्वं जगतां पते तपतपेत्येवं हि वैहायसीं वाणी मे नमशिश्रवश्रुतिसुखां पूर्वं स्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिश्यामा वदा तत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विदोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वश्यमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादन हृद्यगात्रलतया विद्योतिथा शान्तरा त्वत्पादाम्बुज सौरभैककुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटकाद्या कल्पदीप्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणं कारणम् विश्वेशान्तव रूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचे चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृत सम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितौ
रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैत भवत्स्वरूपमरमित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमततं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभास्य गिरं प्रतोऽस्य नितरान् तच्चित्तगूढस्वयम् सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघता इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनम् वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।